विषयः वेदभाष्यप्राधान्यं प्रस्तोता डॉक्टर आर् कृष्णमूर्तिशास्त्री चेन्नै प्रतिपाद्यविषयाः पूर्वम् उपोद्घातः वेदविषये यज्ञविषये च तत्र च सर्वैः ब्रह्मा इत्युक्त आथर्वणिकविषयप्रस्तावः अनन्तरं वेदस्वरूपविवरणं स्वाध्याय अध्यायविधिः अङ्गाध्ययनम् अर्थज्ञानप्रशंसा वेदार्थज्ञानात् फलभेदः काण्डत्रयविवरणं तदनु अथर्ववेदविषयः व्याख्यायते अनन्तरं केचन विशिष्टाः सार्वजनीनाः विषयाः दृष्टान्तत्वेन स्वीकृत्य सम्यक् विव्रियन्ते ततः परं वेदशब्दानां प्रभावः प्रस्तूयते अनन्तरम् अन्नादिकं चेतनकर्तृकमेव इति प्रतिपाद्यते तदनु विभिन्नमन्त्रप्रकाराः प्रस्तूयन्ते प्लुते विचारविषयः तथा प्रार्थनादिविषयश्च प्रस्तूयते अनन्तरं वेदेषु उपलभ्यमानवैज्ञानिकांशाः गुणवादत्वेन अनुवादत्वेन भूतार्थवादत्वेन च विविच्यन्ते